श्री गणेशाय नमः। अथ श्री विचित्रवीर हनुमन् मालामन्त्रः विनियोगः। ॐ अस्य श्री विचित्रवीर हनुमन्माला मन्त्रस्य श्रीरामचन्द्रो भगवान् ऋषिः अनुष्टुप् छन्दः श्री विचित्रवीर हनुमान् देवता ममाभीष्ट सिद्ध्यर्थे मालामन्त्र जपे विनियोगः। अथ करन्यासः। ॐ ह्रां अङ्गुष्ठाभ्यां नमः। ॐ ह्रीं तर्जनीभ्यां नमः। ॐ ह्रूं मध्यमाभ्यां नमः। ॐ ह्रैं अनामिकाभ्यां नमः। ॐ ह्रौं कनिष्ठिकाभ्यां नमः। ॐ ह्रः करतलकरपृष्ठाभ्यां नमः। अथ अङ्गन्यासः। ॐ ह्रां हृदयाय नमः। ॐ ह्रीं शिरसे स्वाहा। ॐ ह्रूं शिखायै वषट्। ॐ ह्रैं कवचाय हुं। ॐ ह्रौं नेत्रत्रयाय वषट्। ॐ ह्रः अस्त्राय फट्। अथ ध्यानम्। वामे करे वैरवहं वहन्तं शैलं परे शृङ्खलमालयाढ्यं दधानमाध्मात सुवर्णवर्णं भजे ज्वलत्कुण्डलमाञ्जनेयम्। ॐ नमो भगवते विचित्रवीर हनुमते प्रलयकालानल प्रभाज्वलत् प्रतापवज्रदेहाय अञ्जनागर्भ सम्भूताय प्रकटविक्रम वीरदैत्य दानव यक्ष राक्षस ग्रहबन्धनाय भूतग्रह प्रेतग्रह पिशाचग्रह साकिनी ग्रह डाकिनी ग्रह काकिनी ग्रह कामिनी ग्रह ब्रह्मग्रह ब्रह्मराक्षस ग्रह चोरग्रह बन्धनाय एहि एहि आगच्छागच्छ आवेशयावेशय मम हृदयं प्रवेशय प्रवेशय स्फुर स्फुर प्रस्फुर प्रस्फुर सत्यं कथय कथय व्याघ्रमुखं बन्धय बन्धय सर्पमुखं बन्धय बन्धय राजमुखं बन्धय बन्धय सभामुखं बन्धय बन्धय शत्रुमुखं बन्धय बन्धय सर्वमुखं बन्धय बन्धय लङ्काप्रासादभञ्जन सर्वजनं मे वशमानय वशमानय श्रीं ह्रीं क्लीं श्रीं सर्वानाकर्षय आकर्षय शत्रून्मर्दय मर्दय मारय मारय चूर्णय चूर्णय खे खे खे। श्रीरामचन्द्राज्ञया प्रज्ञया मम कार्यसिद्धि कुरु कुरु मम शत्रून् भस्मी कुरु कुरु स्वाहा। ॐ ह्रां ह्रीं ह्रूं ह्रैं ह्रौं ह्रः फट् श्री विचित्रवीर हनुमते मम शत्रून् भस्मी कुरु कुरु हन हन हुं फट् स्वाहा। 11 वारं जपित्वा सर्वशत्रून् वशमानयति नान्यथा इति श्री हनुमद्देवार्पणमस्तु। ॐ नमो भगवते विचित्रवीर हनुमते प्रलयकालानल प्रभाज्वलत् प्रतापवज्रदेहाय अञ्जनागर्भ सम्भूताय प्रकटविक्रम वीरदैत्य दानव यक्ष राक्षस ग्रहबन्धनाय भूतग्रह प्रेतग्रह पिशाचग्रह साकिनी ग्रह डाकिनी ग्रह काकिनी ग्रह कामिनी ग्रह ब्रह्मग्रह ब्रह्मराक्षस ग्रह चोरग्रह बन्धनाय एहि एहि आगच्छागच्छ आवेशयावेशय मम हृदयं प्रवेशय प्रवेशय। स्फुर स्फुर प्रस्फुर प्रस्फुर सत्यं कथय कथय व्याघ्रमुखं बन्धय बन्धय सर्पमुखं बन्धय बन्धय राजमुखं बन्धय बन्धय सभामुखं बन्धय बन्धय शत्रुमुखं बन्धय बन्धय सर्वमुखं बन्धय बन्धय लङ्काप्रासादभञ्जन सर्वजनं मे वशमानय वशमानय श्रीं ह्रीं क्लीं श्रीं सर्वानाकर्षय आकर्षय शत्रून्मर्दय मर्दय मारय मारय चूर्णय चूर्णय खे खे खे। श्रीरामचन्द्राज्ञया प्रज्ञया मम कार्यसिद्धि कुरु कुरु मम शत्रून् भस्मी कुरु कुरु स्वाहा। ॐ ह्रां ह्रीं ह्रूं ह्रैं ह्रौं ह्रः फट् श्री विचित्रवीर हनुमते मम शत्रून् भस्मी कुरु कुरु हन हन हुं फट् स्वाहा। 11 वारं जपित्वा सर्वशत्रून् वशमानयति नान्यथा इति श्री हनुमद्देवार्पणमस्तु। ॐ नमो भगवते विचित्रवीर हनुमते प्रलयकालानल प्रभाज्वलत् प्रतापवज्रदेहाय अञ्जनागर्भ सम्भूताय प्रकटविक्रम वीरदैत्य दानव यक्ष राक्षस ग्रहबन्धनाय भूतग्रह प्रेतग्रह पिशाचग्रह साकिनी ग्रह डाकिनी ग्रह काकिनी ग्रह कामिनी ग्रह ब्रह्मग्रह ब्रह्मराक्षस ग्रह चोरग्रह बन्धनाय एहि एहि आगच्छागच्छ आवेशयावेशय मम हृदयं प्रवेशय प्रवेशय स्फुर स्फुर प्रस्फुर प्रस्फुर सत्यं कथय कथय व्याघ्रमुखं बन्धय बन्धय सर्पमुखं बन्धय बन्धय राजमुखं बन्धय बन्धय सभामुखं बन्धय बन्धय शत्रुमुखं बन्धय बन्धय सर्वमुखं बन्धय बन्धय लङ्काप्रासादभञ्जन सर्वजनं मे वशमानय वशमानय श्रीं ह्रीं क्लीं श्रीं सर्वानाकर्षय आकर्षय शत्रून्मर्दय मर्दय मारय मारय चूर्णय चूर्णय खे खे खे। श्रीरामचन्द्राज्ञया प्रज्ञया मम कार्यसिद्धि कुरु कुरु मम शत्रून् भस्मी कुरु कुरु स्वाहा। ॐ ह्रां ह्रीं ह्रूं ह्रैं ह्रौं ह्रः फट् श्री विचित्रवीर हनुमते मम शत्रून् भस्मी कुरु कुरु हन हन हुं फट् स्वाहा। 11 वारं जपित्वा सर्वशत्रून् वशमानयति नान्यथा इति श्री हनुमद्देवार्पणमस्तु। ॐ नमो भगवते विचित्रवीर हनुमते प्रलयकालानल प्रभाज्वलत् प्रतापवज्रदेहाय अञ्जनागर्भ सम्भूताय प्रकटविक्रम वीरदैत्य दानव यक्ष राक्षस ग्रहबन्धनाय भूतग्रह प्रेतग्रह पिशाचग्रह साकिनी ग्रह डाकिनी ग्रह काकिनी ग्रह कामिनी ग्रह ब्रह्मग्रह ब्रह्मराक्षस ग्रह चोरग्रह बन्धनाय एहि एहि आगच्छागच्छ आवेशयावेशय मम हृदयं प्रवेशय प्रवेशय स्फुर स्फुर प्रस्फुर प्रस्फुर सत्यं कथय कथय व्याघ्रमुखं बन्धय बन्धय सर्पमुखं बन्धय बन्धय राजमुखं बन्धय बन्धय सभामुखं बन्धय बन्धय शत्रुमुखं बन्धय बन्धय सर्वमुखं बन्धय बन्धय लङ्काप्रासादभञ्जन सर्वजनं मे वशमानय वशमानय श्रीं ह्रीं क्लीं श्रीं सर्वानाकर्षय आकर्षय आकर्षय शत्रून् मर्दय मर्दय मारय मारय चूर्णय चूर्णय खे खे खे। श्रीरामचन्द्राज्ञया प्रज्ञया मम कार्यसिद्धि कुरु कुरु मम शत्रून् भस्मीकुरु कुरु स्वाहा। ॐ ह्रां ह्रीं ह्रूं ह्रैं ह्रौं ह्रः फट् श्री विचित्रवीर हनुमते मम शत्रून् भस्मीकुरु कुरु हन हन हूं फट् स्वाहा। 11 वारं जपित्वा सर्वशत्रून् वशमानयति नान्यथा इति श्री हनुमद्देवार्पणमस्तु। ॐ नमो भगवते विचित्रवीर हनुमते प्रलयकालानल प्रभाज्वलत् प्रतापवज्रदेहाय अञ्जनागर्भ सम्भूताय प्रकट विक्रम वीरदैत्य दानव यक्ष राक्षस ग्रहबंधनाय भूतग्रह प्रेतग्रह पिशाचग्रह साकिनी ग्रह डाकिनी ग्रह काकिनी ग्रह कामिनी ग्रह ब्रह्मग्रह ब्रह्मराक्षस ग्रह चोरग्रह बंधनाय एहि एहि आगच्छागच्छ आवेशयावेशय मम हृदयं प्रवेशय प्रवेशय स्फुर स्फुर प्रस्फुर प्रस्फुर सत्यं कथय कथय व्याघ्रमुखं बन्धय बन्धय सर्पमुखं बन्धय बन्धय राजमुखं बन्धय बन्धय सभामुखं बन्धय बन्धय शत्रुमुखं बन्धय बन्धय सर्वमुखं बन्धय बन्धय लङ्काप्रासादभञ्जन सर्वजनं मे वशमानय वशमानय श्रीं ह्रीं क्लीं श्रीं सर्वानाकर्षय आकर्षय शत्रून् मर्दय मर्दय मारय मारय चूर्णय चूर्णय खे खे खे। श्रीरामचन्द्राज्ञया प्रज्ञया मम कार्यसिद्धि कुरु कुरु मम शत्रून् भस्मीकुरु कुरु स्वाहा। ॐ ह्रां ह्रीं ह्रूं ह्रैं ह्रौं ह्रः फट् श्री विचित्रवीर हनुमते मम शत्रून् भस्मीकुरु कुरु हन हन हूं फट् स्वाहा। 11 वारं जपित्वा सर्वशत्रून् वशमानयति नान्यथा इति श्री हनुमद्देवार्पणमस्तु। ॐ नमो भगवते विचित्रवीर हनुमते प्रलयकालानल प्रभाज्वलत् प्रतापवज्रदेहाय अञ्जनागर्भ सम्भूताय प्रकट विक्रम वीरदैत्य दानव यक्ष राक्षस ग्रहबंधनाय भूतग्रह प्रेतग्रह पिशाचग्रह साकिनी ग्रह डाकिनी ग्रह काकिनी ग्रह कामिनी ग्रह ब्रह्मग्रह ब्रह्मराक्षस ग्रह चोरग्रह बंधनाय एहि एहि आगच्छागच्छ आवेशयावेशय मम हृदयं प्रवेशय प्रवेशय स्फुर स्फुर प्रस्फुर प्रस्फुर सत्यं कथय कथय व्याघ्रमुखं बन्धय बन्धय सर्पमुखं बन्धय बन्धय राजमुखं बन्धय बन्धय सभामुखं बन्धय बन्धय शत्रुमुखं बन्धय बन्धय सर्वमुखं बन्धय बन्धय लङ्काप्रासादभञ्जन सर्वजनं मे वशमानय वशमानय श्रीं ह्रीं क्लीं श्रीं सर्वानाकर्षय आकर्षय शत्रून् मर्दय मर्दय मारय मारय चूर्णय चूर्णय खे खे खे। श्रीरामचन्द्राज्ञया प्रज्ञया मम कार्यसिद्धि कुरु कुरु मम शत्रून् भस्मीकुरु कुरु स्वाहा। ॐ ह्रां ह्रीं ह्रूं ह्रैं ह्रौं ह्रः फट् श्री विचित्रवीर हनुमते मम शत्रून् भस्मीकुरु कुरु हन हन हूं फट् स्वाहा। 11 शतवारं जपित्वा सर्वशत्रून् वशमानयति नान्यथा इति श्री हनुमद्देवार्पणमस्तु। ॐ नमो भगवते विचित्रवीर हनुमते प्रलयकालानल प्रभाज्वलत् प्रतापवज्रदेहाय अञ्जनागर्भ सम्भूताय प्रकटविक्रम वीरदैत्य दानव यक्ष राक्षस ग्रहबन्धनाय भूतग्रह प्रेतग्रह पिशाचग्रह साकिनी ग्रह डाकिनी ग्रह काकिनी ग्रह कामिनी ग्रह ब्रह्मग्रह ब्रह्मराक्षसग्रह चोरग्रह बन्धनाय एहि एहि आगच्छागच्छ आवेशयावेशय मम हृदयं प्रवेशय प्रवेशय स्फुर स्फुर प्रस्फुर प्रस्फुर सत्यं कथय कथय व्याघ्रमुखं बन्धय बन्धय सर्पमुखं बन्धय बन्धय राजमुखं बन्धय बन्धय सभामुखं बन्धय बन्धय शत्रुमुखं बन्धय बन्धय सर्वमुखं बन्धय बन्धय लङ्काप्रासादभञ्जन सर्वजनं मे वशमानय वशमानय श्रीं ह्रीं क्लीं श्रीं सर्वानाकर्षय आकर्षय शत्रून् मर्दय मर्दय मारय मारय चूर्णय चूर्णय खे खे खे। श्रीरामचन्द्राज्ञया प्रज्ञया मम कार्यसिद्धि कुरु कुरु मम शत्रून् भस्मी कुरु कुरु स्वाहा। ॐ ह्रां ह्रीं ह्रूं ह्रैं ह्रौं ह्रः फट् श्री विचित्रवीर हनुमते मम शत्रून् भस्मी कुरु कुरु हन हन हुं फट् स्वाहा। 11 शतवारं जपित्वा सर्वशत्रून् वशमानयति नान्यथा इति श्री हनुमद्देवार्पणमस्तु। ॐ नमो भगवते विचित्रवीर हनुमते प्रलयकालानल प्रभाज्वलत् प्रतापवज्रदेहाय अञ्जनागर्भ सम्भूताय प्रकटविक्रम वीरदैत्य दानव यक्ष राक्षस ग्रहबन्धनाय भूतग्रह प्रेतग्रह पिशाचग्रह साकिनी ग्रह डाकिनी ग्रह काकिनी ग्रह कामिनी ग्रह ब्रह्मग्रह ब्रह्मराक्षसग्रह चोरग्रह बन्धनाय एहि एहि आगच्छागच्छ आवेशयावेशय मम हृदयं प्रवेशय प्रवेशय स्फुर स्फुर प्रस्फुर प्रस्फुर सत्यं कथय कथय व्याघ्रमुखं बन्धय बन्धय सर्पमुखं बन्धय बन्धय राजमुखं बन्धय बन्धय सभामुखं बन्धय बन्धय शत्रुमुखं बन्धय बन्धय सर्वमुखं बन्धय बन्धय लङ्काप्रासादभञ्जन सर्वजनं मे वशमानय वशमानय श्रीं ह्रीं क्लीं श्रीं सर्वानाकर्षय आकर्षय शत्रून् मर्दय मर्दय मारय मारय चूर्णय चूर्णय खे खे खे। श्रीरामचन्द्राज्ञया प्रज्ञया मम कार्यसिद्धि कुरु कुरु मम शत्रून् भस्मी कुरु कुरु स्वाहा। ॐ ह्रां ह्रीं ह्रूं ह्रैं ह्रौं ह्रः फट् श्री विचित्रवीर हनुमते मम शत्रून् भस्मी कुरु कुरु हन हन हुं फट् स्वाहा। 11 शतवारं जपित्वा सर्वशत्रून् वशमानयति नान्यथा इति श्री हनुमद्देवार्पणमस्तु। ॐ नमो भगवते विचित्रवीर हनुमते प्रलयकालानल प्रभाज्वलत् प्रतापवज्रदेहाय अञ्जनागर्भ सम्भूताय प्रकटविक्रम वीरदैत्य दानव यक्ष राक्षस ग्रहबन्धनाय भूतग्रह प्रेतग्रह पिशाचग्रह शाकिनीग्रह डाकिनीग्रह काकिनीग्रह कामिनीग्रह ब्रह्मग्रह ब्रह्मराक्षसग्रह चोरग्रह बन्धनाय एहि एहि आगच्छागच्छ आवेशयावेशय मम हृदयं प्रवेशय प्रवेशय स्फुर स्फुर प्रस्फुर प्रस्फुर सत्यं कथय कथय व्याघ्रमुखं बन्धय बन्धय सर्पमुखं बन्धय बन्धय राजमुखं बन्धय बन्धय सभामुखं बन्धय बन्धय शत्रुमुखं बन्धय बन्धय सर्वमुखं बन्धय बन्धय लङ्काप्रासादभञ्जन सर्वजनं मे वशमानय वशमानय श्रीं ह्रीं क्लीं श्रीं सर्वानाकर्षय आकर्षय शत्रून् मर्दय मर्दय मारय मारय चूर्णय चूर्णय खे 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 श्रीरामचन्द्राज्ञया प्रज्ञया मम कार्यसिद्धि कुरु कुरु मम शत्रून् भस्मी कुरु कुरु स्वाहा। ॐ ह्रां ह्रीं ह्रूं ह्रैं ह्रौं ह्रः फट् श्री विचित्रवीर हनुमते मम शत्रून् भस्मी कुरु कुरु हन हन हुं फट् स्वाहा। 11 वारं जपित्वा सर्वशत्रून् वशमानयति नान्यथा इति श्री हनुमद्देवार्पणमस्तु। ॐ नमो भगवते विचित्रवीर हनुमते प्रलयकालानल प्रभाज्वलत् प्रतापवज्रदेहाय अञ्जनागर्भ सम्भूताय प्रकटविक्रम वीरदैत्य दानव यक्ष राक्षस ग्रहबन्धनाय भूतग्रह प्रेतग्रह पिशाचग्रह शाकिनीग्रह डाकिनीग्रह काकिनीग्रह कामिनीग्रह ब्रह्मग्रह ब्रह्मराक्षसग्रह चोरग्रह बन्धनाय एहि एहि आगच्छागच्छ आवेशयावेशय मम हृदयं प्रवेशय प्रवेशय स्फुर स्फुर प्रस्फुर प्रस्फुर सत्यं कथय कथय व्याघ्रमुखं बन्धय बन्धय सर्पमुखं बन्धय बन्धय राजमुखं बन्धय बन्धय सभामुखं बन्धय बन्धय शत्रुमुखं बन्धय बन्धय सर्वमुखं बन्धय बन्धय लङ्काप्रासादभञ्जन सर्वजनं मे वशमानय वशमानय श्रीं ह्रीं क्लीं श्रीं सर्वानाकर्षय आकर्षय शत्रून् मर्दय मर्दय मारय मारय चूर्णय चूर्णय खे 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 श्रीरामचन्द्राज्ञया प्रज्ञया मम कार्यसिद्धि कुरु कुरु मम शत्रून् भस्मी कुरु कुरु स्वाहा। ॐ ह्रां ह्रीं ह्रूं ह्रैं ह्रौं ह्रः फट् श्री विचित्रवीर हनुमते मम शत्रून् भस्मी कुरु कुरु हन हन हुं फट् स्वाहा। 11 वारं जपित्वा सर्वशत्रून् वशमानयति नान्यथा इति श्री हनुमद्देवार्पणमस्तु। ॐ नमो भगवते विचित्रवीर हनुमते प्रलयकालानल प्रभाज्वलत् प्रतापवज्रदेहाय अञ्जनागर्भ सम्भूताय प्रकटविक्रम वीरदैत्य दानव यक्ष राक्षस ग्रहबन्धनाय भूतग्रह प्रेतग्रह पिशाचग्रह शाकिनीग्रह डाकिनीग्रह काकिनीग्रह कामिनीग्रह ब्रह्मग्रह ब्रह्मराक्षसग्रह चोरग्रह बन्धनाय एहि एहि आगच्छागच्छ आवेशयावेशय मम हृदयं प्रवेशय प्रवेशय स्फुर स्फुर प्रस्फुर प्रस्फुर सत्यं कथय कथय। व्याघ्रमुखं बन्धय बन्धय सर्पमुखं बन्धय बन्धय राजमुखं बन्धय बन्धय सभामुखं बन्धय बन्धय शत्रुमुखं बन्धय बन्धय सर्वमुखं बन्धय बन्धय लङ्काप्रासादभञ्जन सर्वजनं मे वशमानय वशमानय श्रीं ह्रीं क्लीं श्रीं सर्वानाकर्षय आकर्षय शत्रून् मर्दय मर्दय मारय मारय चूर्णय चूर्णय खे खे खे। श्रीरामचन्द्राज्ञया प्रज्ञया मम कार्यसिद्धि कुरु कुरु मम शत्रून् भस्मी कुरु कुरु स्वाहा। ॐ ह्रां ह्रीं ह्रूं ह्रैं ह्रौं ह्रः फट् श्री विचित्रवीर हनुमते मम शत्रून् भस्मी कुरु कुरु हन हन हुं फट् स्वाहा। 11 वारं जपित्वा सर्वशत्रून् वशमानयति नान्यथा इति श्री हनुमद्देवार्पणमस्तु।